व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः चलति। अद्य आर्धधातुके इति अधिकारसूत्रं वर्तते, तद्विषये व्याख्यानं भवति। आर्धधातुके इति सूत्रविषये काशिकाकारः स्वीयं व्याख्यानं प्रस्तौति। अर्धधातुके इत्यधिकारः, अर्धधातुके इति सूत्रम् अधिकारसूत्रं वर्तते। तत्र कस्मात् प्राक् या किं सूत्रम् अभिवाप्य वा अधिकारः वर्तते एतस्य अर्धधातुके इति अधिकारसूत्रस्य, तद्विषये काशिकाकारः कथयति। न ल्यपि इति प्राक् एतस्मात् यदित ऊर्ध्वम् अनुक्रमिष्यामः अर्धधातुके इत्येवं तद्वेदितव्यम्। अर्थात न्यलेपि इत्यतः प्राक्, सूत्रात् प्राक् एतस्मात् यदितः ऊर्ध्वम् अनुक्रमिष्यामः, अर्थात इसे एतस्य अधिकारं करिष्यामः यत् आर्धधातुके इत्येवं वेदितव्यम्। अर्थात यानि कार्याणि भवन्ति तानि सर्वाणि आर्धधातुके परे भवन्ति। यथा अतो लोपः आर्धधातुके परे अतः कारस्य तत्र अतः लोपः भवति। यथा चिकीर्षिता इति वर्तते, चिकीर्षिता जिहीर्षिता। अत्र चिकीर्षिता जिहीर्षिता इत्यत्र सन्नन्त क्री धातोः सन्नन्त ह्री धातोः चिकीर्ष जिहीर्ष इति अवस्थायां धातु संज्ञायां जातायां यदा डबल त्रिचौ इति सूत्रेण त्रिच प्रत्ययः क्रियते, तदा चिकीर्ष त्रिच इत्यवस्थायां त्रिच इत्यस्य आर्धधातु संज्ञायां जातायां तस्मिन् आर्धधातुके परे अत्र आर्धधातुक षेड् बलादे इति सूत्रेण अत्र इडागमः भवति। चिकीर्ष इट् त्रि जिहीर्ष इट् ति, अत्र इटः अत्र टकारे संज्ञा लोपे कृते अत्र चिकीर्ष इति सन घटकः यः अकारः तस्य आर्धधातुके त्रिचि परे अस्य लोपः भवति अकारस्य। तेन चिकीर्षित्री स्वादिकारे कृते सति चिकीर्षिता जिहीर्षिता इति रूपं सिद्ध्यति। प्रश्नः भवति आर्धधातुके इति अधिकारसूत्रस्य का आवश्यकता है। बलादि प्रत्यय परे स्वयमेव स्यात् इडागमः, अतएव प्रत्यय परे अतो लोपः इति लोपः भवति। किमर्थम् अर्थ आर्धधातुके इत्यस्य अधिकारस्य आवश्यकता है। तदा उच्यते भवति भवतः, अत्रापि इडागमापत्तिः स्यात् बलादित्वस्य तत्र सत्त्वात्। तन्न भवेत् इति कृत्वा आर्धधातुके इत्यधिकारसूत्रम् अत्र क्रियते। अधिप्रवृत्तिभ्यः शपः इति लुग् वचनं प्रत्ययलोपलक्षण प्रतिषेधार्थं स्यात् इत्येतन्न ज्ञापकं शपो लोपाभावस्य चेदुच्यते। यत् अधिप्रवृत्तिभ्यः शपः इति यत् लुग् भवति तेन ज्ञाप्यते यत् शपि परे अत्र लोपः न भवति, नहीं भवति इत्यत्रापि शप इत्यत्र शप परे भव घटकस्य अत्र लोपः स्यात्। शपः लोपाभावस्य, शपः यतोहि अधिप्रत्ययः शपः इति तत्र
कारणमेवं भवति यदा आर्धातुके ग्रहणं न क्रियते तत्र भवति भवतः इत्यत्र तीति सार्वधातुके प्रत्यये परे भवघटकस्य शपः अकारस्य लोपः स्यात्। तत्र प्रश्नः भवति लोपस्तु न भवितुमर्हति। कथमिति? अधिप्रभ्यः शपः इति सूत्रेण यत् शपः लुक् शास्यते तेन ज्ञाप्यते यत् अत्र शपः लोपः न भवति अतो लोपः इति सूत्रेण। अन्यथा अत्ति इत्यत्रापि अदति इत्यवस्थायां शपिशति अद आति अतो लोपः इति सूत्रेणैव लोपः स्यात्। तदापि अत्ति इति रूपं स्यात्। अधिप्रतिभ्यः शपः इति सूत्रस्य का आवश्यकता है? तो तत्सूत्रं व्यर्थीभूय कल्पयेत् यत् शपः लुक् न भवति, लोपो न भवति। अनेन ज्ञाप्यते तेन शपः लोपाभावात् अधिप्रतिभ्यः शपः इति सूत्रं चरितार्थं भवति। किन्तु अत्र ध्येयम्, अत्र लोपः अनेन सूत्रेण क्रियते, अधिप्रतिभ्यः शपः इत्यनेन च लुक् क्रियते। कथं लुक् क्रियते? तत्र लुग् वचनं प्रत्यलोप लक्षण प्रतिषेधार्थं। यतोहि यदा लुक् इति शब्देन तस्य लोपः भवति तदा प्रत्यलोपे प्रत्ययलक्षणेन प्रत्ययलक्षणम् इति सूत्रेण तत्र प्रत्ययलक्षणेन तत्र तं प्रत्ययम् आदाय अत्र किमपि कार्यं न भवति इत्यर्थः। यतोहि न लोप्ताङ्गस्य इति सूत्रेण तस्य निषेधः भवति। चेत् लोप इति क्रियेत तर्हि प्रत्यलोप प्रत्ययलक्षणम् इति सूत्रेण तस्य सत्त्वात् अन्यदपि कार्यं स्यात्, तन्न भवेत् इति कृत्वा अत्र अधिप्रतिभ्यः शपः इति लुग्वचनं प्रत्यलोप लक्षणं प्रतिषेधार्थं स्यात् इत्येतं तद्ज्ञापकं न भवितुमर्हति लोपाभावस्य इत्युच्यते। एवं यस्य हलः बेभिदिता बेभिदितुं विभेदितव्यम्। अत्र यस्य हलः इत्यत्रापि तथैव यस्य हलः इति सूत्रं यद् वर्तते तत्सूत्रं तत्र तावत् यकारस्य लोपं विदधाति। तस्य लोपः कथं भवति इति विषये तावत् विचारयामः। तत्र अत्र यस्य लोपः अर्थात् अत्र यः यकारः अत्र यङः भवति तस्य लोप विषये एतत् चिन्तनं वर्तते। तत्र यकारस्य लोप विधायकम् अत्र एवं अत्र यस्य हलः इति सूत्रं वर्तते। यस्य हलः इति सूत्रमेव तत्र हलः परस्य यकारस्य लोपं विदधाति। तत्सूत्रं तावत् यङन्तप्रकरणे एव समागतं वर्तते। तत्र यङलुगन्तविषयेपि तच्चिन्तनमस्ति। तदित्थं तस्य विषये चिन्तयामः वयं। तत्र यस्य हलः इति सूत्रस्य तावत् अर्थः भवति यत् हलः परस्य यः शब्दस्य लोपः स्यात् आर्धातुके परे। यथा अत्र प्रयोगः भवति बेभिदिता इति। अतिशयेन भिद्यते या अतिशयेन भिनत्ति पुनर्वा भिनत्ति इति बेभिद्यते। तत्र बेभिद्य इति भवति यङि सति। बेभिद्य इत्यवस्थायां धातुसंज्ञायां जातायां डबुल त्रिचौ इति सूत्रेण अत्र त्रिच् प्रत्ययः बेभिद्य त्रिच् इति भवति।
त्रिचित्र चकार संज्ञायां जातायां वैभिद्य त्रि इति जायते। त्रि इत्यस्य आर्धातुक संज्ञा भवति। अत्र किं जायते आर्धातुके परे आर्धातुके इत्यस्य अधिकारः सत्वात् अत्र य इति समुदायस्य लोपः भवति यस्य हलः परस्य य शब्दस्य लोपः स्यात् आर्धातुके परे। य शब्दस्य इत्यर्थे अकार विशिष्टस्य यकारस्य लोपः भवति आर्धातुके परे। तेन वेभिदिता वेभिदितुम् इति भवति एवं वेभिदितव्यम् इत्यपि जायते। आर्धातुके परे ए भवति इति कथितम्। तेन यत्र कुत्रापि सार्वधातुके परे भवति तर्हि तस्य लोपः न स्यात् न भवति। तेन वेभिद्यते इत्यत्र न भवति। अतएव आर्धातुके इत्यस्य अधिकारस्य पूर्वं सम्यक् प्रयोजनं वर्तते। एवं णेरण्टि इत्यत्र कारण हारण न्यासस्रन्थो युच् कार्यते इति कारण हार्यते इति हारण कार्य धातु हारि धातु अत्र न्यासस्रन्थो युच् इति युच् प्रत्यय स्त्रियां विक्ति नित्यस्य अधिकारे वर्तते अयं प्रत्ययः। यु इत्यस्थाने अन इति आदेशः भवति। तेन क्रिकारी अन हारि अन इति जायते। अत्र युच् प्रत्ययस्य आर्धातुकत्वात् तस्मिन् परे णेर निट् इति सूत्रेण णेर् लोपः भवति। तेन रेफः अनघटके अकारे सम्मिल्यते। तेन कारण हारण इति भवति। स्त्रीत्वविवक्षां टापि स्वादिकारे कृते सति कारण हारण इति रूपं सिद्ध्यति। अत्र आर्धातुके इति न स्यात् तर्हि न भवितुम् अर्हति। आर्धातुके इति किं कारयति हारयति इत्युक्तं वर्तते। आतो लोप इति च इति सूत्रेण आकारस्य लोपः भवति। सोऽपि लोपः आर्धातुके परे भवति। यथा ययतुः ययौ ययौ ययतुः ययुः इति भवति। या प्रापणे धातुः लिट् लकारः प्रथम पुरुष द्विवचने तत्र तस् इति आदेशः तस् इत्यस्थाने अतुस् इति आदेशः भवति। तेन या अतुस् इत्यवस्थायां द्वित्वादिकार्ये सति यया अतुस् इति जायते। आर्धातुके परे आतो लोपि च इति सूत्रेण या घटकस्य आकारस्य लोपे कृते सति ययतुः ययुः इति भवति। एवं वा धातुः भवतुः बभुः इति भवति। आर्धातुके किं यान्ति वान्ति अत्र न जायते अतो यत्र सार्वधातुके परे भवति। एवं घूमास्था कापा जहाति साम हलि अनेन सूत्रेणापि तत्र आर्धातुके परे एव ईत्वं जायते। यथा दीयते धीयते अत्र दा धातुः धा धातुः अत्र लट् लकारः भवति कर्मणि लट् लकारः। तेन तस्मात् त प्रत्ययः धाता धाता इति भवति। टितादि प्रति इत्ते सार्वधातुक संज्ञायां जातायां सार्वधातुके यक् इति यक् प्रत्ययः भवति। यक् प्रत्ययः तिंसित् भिन्नत्वात् अर्धातुक संज्ञकः। तस्मिन् परे अत्र दा घटकस्य आकारस्य धा घटकस्य आकारस्य स्थाने घूमास्था इति सूत्रेण अत्र ईत्वं जायते। तेन दीयते धीयते इति रूपं सिद्ध्यति। अत्र खलु आर्धातुके इति ग्रहणं न चेत् स्यात् तर्हि अत्रापि ईत्वं न भवितुमर्हेत्। अतएव आर्धातुक ग्रहणं क्रियते। अतएव आर्धातुकत्वाभावात् अदाताम् अधाताम् अत्र न भवति। अत्र लोपः न जायते। वान्यस्य संयोगादेः इति सूत्रं वर्तते। वान्यस्य संयोगादेः इति सूत्रं किं करोति? अत्र विकल्पेन ईत्वं विदधाति। तेन यदा ईत्वं आर्धातुके परे एव तेन स्नेयात् इति भवति। यदा न भवति तर्हि स्नायात् भवति। आर्धातुके इति किं स्नायात्। अत्र श्नासौचे धातोः एतत् विधिलिङ्गलकारस्य रूपं वर्तते। तो एवं आशीर्लिङ्गः अन्यत्र न भवति। अत्र आशीर्लिङ्ग विषये तु आर्धातुक संज्ञा भवति तत्रैव भवति। आशीर्लिङ्ग भिन्न विषये न भवति। स्नायात् इति यत् रूपम् आर्धातुक इति किम् उच्यते तो एतत् रूपं विधिलिङ्गलकारस्य रूपं वर्तते। स्नेयात् स्नायात् इत्यत्र तु आशीर्लिङ्गलकारस्य अतएव उच्यते आशीर्लिङ्गः अन्यत्र न भवति इत्यर्थः।
एवं सचिर सीयुट ताशिषु भाव करणो रूपदेह से झन ग्रह दृशाम वा चिण्वदिश्च अतेन चिण्वदिट कार्यं भवति चिण्वद्भाव ईडागमश्च अत्रापि अर्थातुके परे भवति तेन कार्यविशिष्ट इत्यत्र क्री धातोः अत्र अत्र अर्धातुके परे एव अत्र चिण्वदिति सति कार्यशिष्ट इति जायते सीयुट परे भाव तत्र भाव कर्मणि तत्र कर्मणि भवति लकारः कर्मणि लकारे कृते सति अत्र यदा क्री धातोः कर्मणि लकारः अत्र आशीस्लिङ्ग लकारः वर्तते तत्र ता प्रत्ययः प्रथम पुरुषैकवचने अत्र अत्र किं भवति अत्र लिङ्गः तकारस्य स्यूडागमः भवति तेन क्री सीयुट ता इति जायते सीयुट इत्यत्र यकारस्य तत्र सीयुट इत्यत्र उकारटकारस्य लोपे सीयटा इति जायते एवं तस्य आर्धातुक संज्ञा भवति तत्र आर्धुक संज्ञायां जातायाम् अर्थ अर्धातुकस्य डोला इति डागमस्य प्राप्ति भवति तं प्रबाद्य अत्र अर्धातुके परे एव स्यसिट् सीयुट् तासिषु इति सूत्रेण अत्र इडागमः भवति चिण्युद्भावः भवति चिण्युद्भावात् अत्र वृद्धौ सत्यां कार्यशिष्ट इति जायते यकारस्य लोपः भवति सुडागमोऽपि भवति सर्वस्य षत्वादि कार्ये कृते सति कार्यशिष्ट हारिशिष्ट इति भवति अत्र आर्धातुके परे एव चिण्युद्भावः इडागमश्च जायते अन्यथा न भवितुमर्हति अतएव क्रियेत ह्रियेत अत्र न भवति यतोहि अत्र तत्र लिङ्गलकारः वर्तते किन्तु विधिलिङ्गलकारः तत्र लिङ्गादेशः सः सार्वधातुकसंज्ञकः भवति अतएव तत्र न जायते यगन्तस्य अजन्तत्वात् चिण्युद्भावे सति वृद्धिः स्यात् यगन्तस्य अजन्तत्वात् यगन्तः भवति अजन्तः चिण्युद्भावे सति वृद्धिः स्यात् ततश्च युक् प्रसज्येत अत्र यगन्तः यत् वर्तते तस्य सः अजन्तः भवति अजन्तः चिण्युद्भावे सति अत्र वृद्धिः स्यात् ततश्च युक् स्यात् एवं एतस्य रूपम् अग्रे तत्र उच्यते अतो लोपो यलोपश्च निलोपश्च प्रयोजनम् आलोपः मेत्वं च चिण्युद्भावस्य सीयुटि किं किं कार्यं भवति अत्र अर्धातुक इत्यस्य अधिकारात् पूर्वम् अतो लोपः यस्य उदाहरणं दत्तम् अनन्तरं यलोपः यस्य हल इति सूत्रेण पुनः णिलोपः हारणाकारण इति उदाहरणं दत्तम् आलोपः आतो लोपः ययतुः अययतुः ययुः भवतुः बहु इति प्रयोजनं दत्तम् ईत्वं घूमास्था इति एत्वं वान्यसंयोगादेः इति एत्वम् एवं चिण्वद्भावश्च सीयुटि चिण्वद्भावश्च एतानि प्रयोजनानि आर्धातुकस्य अत्र दर्शितानि सन्ति भाष्ये तो एवं एतस्य व्याख्यानम् अत्र जातं वर्तते अधुना पश्यामः वयं भाष्यग्रन्थं भाष्ये तावत् कीदृशः विचारः एतस्मिन् सूत्रे समागतः आर्धातुके इति सूत्रस्य विचार परंपरायामेव कैयटः पूर्वं विचारयति अथ द्वितीयाध्याय विहिता आर्धातुक निमित्ता आदेशा इहैव कस्मान्नोक्ता तथा द्वितीयाध्याये आर्धातुक निमित्तकाः ये आदेशाः वर्तन्ते ते आदेशाः अपि अत्रैव कथनीयाः यतोहि आर्धातुके इत्यस्य अधिकारस्तु अत्र वर्तते तर्हि आर्धातुकाधिकार विषयकानि यानि सूत्राणि तानि सर्वाणि अत्रैव कथितव्यानि सन्ति कथं न कथितानि तानि इति तत्र प्रश्नः भवति एवं हि द्विरार्थधातुग्रहणं न कर्तव्यं भवति तेन किं स्यात् वारद्वयम् आर्धातुग्रहणं करणीयं न भवेत् इति प्रश्नः तस्य उत्तरमपि
कैयटः कथयति नैवं शक्यम्। कथं न शक्यम्? आभात शास्त्रीय कार्ये तेषाम् असिद्धत्व प्रसंगात्। यतो हि अत्र एतस्मिन् प्रकरणे तत्र आभीय प्रकरणम् एतत् चलति चेत् तानि सूत्राणि अत्र स्युः तर्हि पूर्वा कृताभिः तत्र कर्तव्याभियं प्रति तत्र कृताभिः प्रभृतयः असिद्धाः स्युः इति कृत्वा तेषां पाठः अत्र न क्रियते। आभाच्छास्त्रीय कार्ये तेषाम् असिद्धत्व प्रसंगात्। ततश्च अस्त्यादेशस्य भुवः बुक् न स्यात्, अनादेशस्य तु स्यात्। तथा चख्यतु इत्यत्र ख्यायः असिद्धत्वात् लोपाप्रसंगः स्यात्। एतेषु अत्र एतासु विप्रतिपत्सु सत्वात् अत्र द्वितीयाध्यायोक्ताः अर्धातुकनिमित्तकाः आदेशाः तद्विधायकानि सूत्राणि अत्र न कथितानि सन्ति। अतएव तेषां विषये अत्र नोक्तम्। प्रश्नः भवति भवतु नाम आर्धातुकी अधिकारसूत्रम् अत्र भवता उपदिष्टम्, तर्हि एतत् सूत्रस्य प्रयोजनानि कानि भवितुमर्हन्ति? तानि प्रयोजनानि अत्र भाष्यकारः पूर्वं श्लोकमाध्यमेन अनन्तरं व्याख्यानेन वदति। अतो लोपो यलोपश्च निलोपश्च प्रयोजनम् आलोपयित्वमेत्तं च चिण्वद्भावाश्च सीयुति। यथा एतत् पद्यं काष्ठग्रन्थे यद्वर्तते तथा अस्मादेव स्थानात् गृहीतं वर्तते तत्पद्यम्। अतो लोपः इति सूत्रेणैव लोपः भवति। यस्य विषये पूर्वम् उक्तमासीत् चिकीर्षता चिकीर्षितुम्। अत्र सन्नन्त चिकीर्ष धातोः अत्र त्रिच प्रत्ययः तुमुन् प्रत्ययः। त्रिच प्रत्ययोपि अर्धातुक संज्ञा तुमुन् प्रत्ययोपि अर्धातुक संज्ञा। तस्मिन् परे तत्र इडागमे च सति चिकीर्ष इ त्रिच चिकीर्ष इ तुम इत्यवस्थायाम् अत्र तत्र अतो लोपः इति सूत्रेण सन घटकस्य अकारस्य लोपः भवति अर्धातुके त्रिचि तुमिनि च परे। तेन स्वादिकार्ये कृते सति चिकीर्षिता चिकीर्षितुम् रूपं जायते। अर्धातुक ग्रहणादेव यत्र सार्धातुक परे स्थिति भवति तत्र तु अतो लोपः इति सूत्रस्य प्रवृत्तिर्न भवति। तेन चिकीर्षति इत्यत्र दोषः न जायते। तदा उच्यते यत् प्रयोजनं भवता अत्र दत्तम् तत् युक्त संगतम नास्ति। कथमिति? नहीं तदस्य अस्त्वत्र सनः अकारस्य लोपः शपः अकारस्य श्रवणं भविष्यति। अत्र चिकीर्षति इत्यत्र शपः लोपः भवन् नाम सन घटकस्य अकारस्य लोपः स्यात्। तत्रापि शपः अकारस्य तु श्रवणं स्यादेव। तन् चिकीर्षति रूपं तु स्यादेव। का हानिः इति प्रश्नः भवति अत्र। नहि तदस्ति प्रयोजन अस्त्वत्र सनः अकारस्य लोपः शपः अकारस्य श्रवणं भविष्यति। तदा उच्यते तो शप एव तर्हि मा भूत्। शपः का आवश्यकता विधानस्य? अत्र शप एव तर्हि मा भूत् इति कथनं कथं भवति भाष्यकारस्य इति तावत् विचारणीयः। अत्र कैयटः कथयति शप विधानं तु प्रत्ययलक्षणेन गुणाद्यर्थं स्यात्। शप विधानं किमर्थं वर्तते? प्रत्ययलक्षणेन गुणाद्यर्थं गुणादिकार्यं स्यात् तदर्थं वर्तते। अतो दीर्घम् इत्यस्य सर्वत्र आकार लोपे क्वः अवकाशः इति चेत् यदा अतो दीर्घो यञ् इत्यस्य सर्वत्र आकारस्य लोपः एव स्यात्
सनः सकारस्तत्र लो तस्य चरितार्थः कथं भवति इति प्रश्नः जातः। तदा उच्यते वचनात् अतो लोपं बाधित्वा पचावः इत्यादौ प्रवर्तेत। तत्र च कृतार्थम अतुपदेशात् लसार्वधातुकानुदात्तत्वम् अज्ञापकं सर्वधातुके अतः लोपाभावस्य। तत्र कृतार्थम अदुपदेशात् लसार्वधातुकम् अत्र अनुदात्तत्वम् अत्र अज्ञापकम् किम सार्वधातुके परे अतः लोपः न भवति एवं रूपेण अत्र ज्ञाप्यते। तात्पर्यमस्ति तत्र लसार्वधातुकम् अनुदात्तत्वम् तत्रैव चरितार्थम् इति बोध्यम् इति रूपेण तत्र समाधानम् अत्र जातं वर्तते। किन्तु एतद् विषये अपि भाष्यकारः कथयति एतदपि नास्ति प्रयोजनम्। आचार्य प्रवृत्तिर् ज्ञापयति न अनेन शपः कार्यस्य लोपः भवति इति। यद् अयम् अधिप्रतिभ्यः शपः लुकं शास्ति। अत्र शपः अकारस्य लोपः न भवति। अत्र यतो हि शपः एव तर्हि मा भूत् अर्थात् शप इत्यस्यापि लोपः स्यात् इत्यर्थः इति प्रश्नस्य आशयः। तदा उच्यते अनेन शपः कार्यस्य लोपः न भवति यत् अयम् आदिप्रवृद्ध्या शपः इति लुकं शास्ति। अन्यथा सर्वत्र अनेनैव लोपः स्यात्। अधिप्रतिभ्यः शपः इति सूत्रस्य का आवश्यकता? तत्सूत्रं व्यर्थं सत् ज्ञापयति यत् तत्र शपः लोपः न भवति। उच्यते एतदपि ज्ञापकं नास्ति। नैतदस्ति ज्ञापकं। कार्यार्थम् एतत् स्यात्। अत्र कार्यविधानार्थं स्यात्। तत्र वित्तः मृष्टः यथा विदधातोः अत्र विदधातोः अत्र तस् प्रत्यये तत्र शपि लोपे दकारस्य चर्ते वित्तः एवं मृष धातोः अत्रापि तस् प्रत्ययः तत्रापि शपः लुकि सति अत्र मिष्टः इति रूपं भवति। तो अत्र कार्यार्थं नाम प्रत्ययलक्षण प्रतिषेधार्थम प्रत्ययलक्षण प्रतिषेधार्थम अत्र वर्तते। अन्यथा किं स्यात्? शपः लोपः चेत् स्यात् तर्हि प्रत्ययलोपे प्रत्ययलक्षणेन आदाय विदतस् मृषतस् अत्र शपः लोपस्य अत्र प्रत्ययलक्षणे आदाय अत्र पुगंत लघुदस्य सूत्रेण अत्र गुणः स्यात्। तेन वेत्तः मर्ष्टः इति रूपं स्यात् न तु वित्तः मृष्टः इति। तन्न भवेत् एतदर्थम् अत्र लुक् कृतं वर्तते। तर्हि एवं चेत् यत्तर्हि आकारान्तेभ्यः लुकं शास्ति याति वाति अत्र भवतु नाम। अत्र तु गुणस्य कश्चन प्रसंगः। अस्तेश्च असधातोः स्यात्। अस्तेः शपः लुक् स्यात्। अत्रापि न कश्चन दोषः। अत्र तो आकारान्तेभ्यः लुकं शास्ति याति वाति यतरि आकारान्तेभ्यः लुकं शास्ति याति वाति अस्तेश्च शपः लुकं शास्ति। अर्थात् शपः अतो लोपः स्यात् किन्तु यावा प्रभृतयः ये आकारान्तः धातवः तत्र तु अत्र लोपस्य प्रसंगः अत्र कथं भवितुमर्हेत् इति विषये अत्र चिन्तनम्। अत्र सम्यक्तया प्रदीपकारः इमं भाष्यग्रन्थं व्याख्याति। यदि शपः अतो लोपः स्यात् यावा प्रभृतयः आकारान्ताः भुवादिषु एव पठ्येरन् न त्यदादिषु लुगलोपयोः तत्र विशेषाभावात्। अर्थात शपः आकारस्य लोपः चेत् भवेत् नाम तर्हि ये आकारान्ताः धातवः सन्ति यावा प्रभृतयः
ते धातवः भुवादिषु एव पठ्येरन् अदादिषु पाठस्य न काचन आवश्यकता। यतो हि लोपो वा भवेत् लुग् वा भवेत् न कश्चन विशेषः, किन्तु पाठः तथा न कृतः वर्तते इति कृत्वा ज्ञायते यत् शपः लोपो न भवति। अत्र कश्चन एतद् विषये कथयति चेत् लोपः स्यात् तर्हि संशपा इति कथं भवितुमर्हति? ननु संशपा चोद्यमिदम् पाठस्य अवश्यकर्तव्यत्वात् संशपा इति सिद्धे तदा उच्यते नैव दोषः। विशेषकार्यत्वात् विशिष्टगणपाठस्य विशेषकार्यार्थत्वं भवति। विशेषकार्य साधनाय एव तत्र गणे पाठः भवति धातूनां। तदा प्रश्नः भवति ननु याति ब्राह्मणी यान्ति ब्राह्मणी इत्यादौ शप्सनोर् नित्यम् इति प्रत्ययलक्षणे नित्यः नुम मा भूते तदर्थं लुग् विधानं स्यात्। शप्सनोर् नित्यम् इति सूत्रेण नित्यं नुमागमः न भवेत्, एतदर्थम् अत्र तत्र लुग् विधानम् अत्र कृतम्। तेन वैकल्पिकं विधानं भवति। तेन याति ब्राह्मणी यान्ति ब्राह्मणी इति रूपद्वयं सिद्ध्यति। उच्यते एतदपि प्रयोजनं नास्ति, नैतदस्ति। लुमता लुप्ते यदंगम तस्य कार्ये प्रत्ययलक्षण प्रतिषेधः न च नुमागमः तस्यांगस्य कार्यमिति लुक्यपि क्रियमाणे प्रत्ययलक्षण प्रसंगः। तात्पर्यं किं? लुमता लुप्ते यदंगम तत्र अंग विषये अंगस्य कार्ये प्रत्ययलक्षणस्य प्रतिषेधः भवति। यह नुमागमादिकं यत् कार्यं तत् अंगकार्यं नास्ति, तदा तत्र तु प्रत्ययलक्षणेन कार्यं भवितुम् अर्हति, अतः न कश्चन दोषः। सर्वत्र च शपः अतः लोपे विज्ञायमाने शप्सनोर् नित्यमिति प्रत्ययलक्षणं भूतपूर्व विज्ञानं वा आश्रयणीयम् इति नास्तेव लोपयोर् विशेषः इति ज्ञापक एव आकारान्तानाम् अन्येषां च गुणवृद्धिभाजाम् अदहनासादीनाम् अदादिषु पाठः। केषां धातूनां पाठः? तत्र ज्ञापकः एव आकारान्तानाम् अन्येषां च अगुणवृद्धिभाजाम्। यत्र न गुणः भवति न तु वृद्धिर्भवति। अदहनासादीनां तो एवं भूतानाम् अदादिषु पाठः सार्वधातुके अतः लोपाभावस्य सार्वधातुके अतः लोपाभावः भवति। तर्हि प्रश्नः भवति पुनः याति कुले इति कथं सिद्ध्येत? यत् याति यान्ति तो याति कुले इति कथं सिद्ध्येत? कथं तर्हि याति कुले इत्यादौ प्रत्ययलक्षणे न भवति चेत् शपः अकारस्य विशेषणात्। शपः यः अकारः तदन्तात् अंगात् उत्तरस्य शतुः नुम् भवति इति तात्पर्यम्। न च शपि लुप्ते अकारः संभवति। यदि लोपः स्यात् तर्हि अकारः एव न स्यात्, तर्हि अत्र नुमागमः न भवितुमर्हेत्। तो एवं रूपेण अत्र भूयान् विचारः अत्र कैयटेन कृतः वर्तते। भाष्यकारः अत्र अग्रे तावत् विचारयति यत् अस्तु तावत् एतस्य प्रयोजनं वृक्षस्य इति भवति। इदं तर्हि प्रयोजनं वृक्षस्य। अत्र अतो लोपः प्राप्नोति, अकारस्य लोपः अत्र स्यात्। वृक्षस्य इति वृक्षस्य प्लक्षस्य इति अत्र वृक्षगस् इत्यवस्थायाम् अत्र प्रागेव अतो लोपः स्यात्। भूतपूर्वगत्यात्र स्यादेशः। अत्र लोपः प्राप्नुयात् चेत् अर्धातुग्रहणं न स्यात् तर्हि इति कथनस्य आशयः। तत्र प्रश्नः भवति ननु परत्वात् स्यादेशः भविष्यति। यतो हि अत्र वृक्ष ङस् इत्यवस्था वर्तते। ङस् घटकस्य आकारस्य लोपः। वृक्ष अस् इत्यवस्था वर्तते। अत्र स्यादेशस्य प्राप्तिः वर्तते। अतो लोप इति अकार लोपस्य प्राप्तिः वर्तते।
अत्र विचारः आगतः यत्र अतो लोपः पूर्वं भवति अनन्तरं भूतपूर्वगत्या अत्र ङसः अत्र स्यात् एषः स्यात् वृक्षस्य इति रूपसिद्धिः स्यात् तदा उच्यते ननु परत्वात् स्यादेशः भविष्यति स्यादेशे कृते अत्र न भवितुमर्हेत् तत्र कृते सन्निपात परिभाषा अतो लोपो न भविष्यति तदा उच्यते कष्टा इति निर्देशेन अनित्यत्व ज्ञापनात् अनुपस्थानात् अस्याः परिभाषायाः कष्टा इति निर्देशात् अनित्यत्व ज्ञापनात् अनुपस्थानात् अस्याः परिभाषा अर्थात कष्टाय निर्देशेन सा परिभाषा नित्या अतः एतस्याः परिभाषायाः अत्र तु उपस्थानमेव न भवति तर्हि अत्र अतो लोपः स्यादेव तदा उच्यते यल्लोपोऽपि प्रयोजनम् वेभिदिता चेच्छेदिता अर्थात के परे अत्र यस्य हला इति लोपः भवति वेभिद्यते वेभिद्य चेच्छित् इत्यस्मात् आर्धातु ग्रहणं किमर्थं भवति वेभिद्यते चेच्छित् इति न भवति सार्धातु के परे एतत् उदाहरणं भवति एवं णिलोपः प्रयोजनं याज्यते पाच्यते आर्धातु इति किमर्थं पाचयति याजयति एतद् प्रयोजनं वर्तते आर्धातु के परे णिलोपः प्रयोजनं वर्तते एवं आल्लोपः प्रयोजनं ययतु ययु भवतु भवति अत्र आतोलोप इत्येति सूत्रेण आकार लोपः एतत् प्रयोजनं भवति आर्धातु के परे यान्ति वान्ति इत्यत्र न भवति एवं ईत्वम् अपि प्रयोजनं वर्तते धीयते दीयते इत्यत्र घूमास्ता गापा जाति समहल इति सूत्रेण अत्र ईत्वं भवति आर्धातु के परे यकि आर्धातु के परे आदाताम् आधाताम् इत्यत्र न भवति आदाताम् आधाताम् इत्यत्र दा धातोः धा धातोः अत्र लुङ् लकारः अत्र तस् प्रथम पुरुष द्विवचने तस् प्रत्यय अडागम अद तस् अद आधा तस् इति भवति तस्ताम ताम इति ताम इति आदेशः तेन अधा ताम अधा अदाताम इति रूपं जायते अत्र किं भवति चिली भवति चिले स्थाने सिच भवति गाते सा घुवा भूभ्यः सिचा प्रश्नपदेश इति सूत्रेण अत्र सिचः लोपो जायते तेन अदाताम अधाताम इति रूपं सिद्ध्यति अत्र ताम इति सार्धातुक संज्ञकं वर्तते ताम इति प्रत्ययः सार्धातुक संज्ञकः अतः अत्र तस्मिन् परे अत्र धा घटकस्य दा घटकस्य आकारस्य लोपः न भवति सार्धातुक परत्वात् अन्यथा अत्रापि लोपः स्यात् एतत् प्रयोजनं चिणवद् भावश्च सीयुटि सीयुटि परे चिणवद् भावः चिणवद् भावे सीयुटि किम् उदाहरणं कार्यशिष्ट हारिशिष्ट इति उदाहरणं भवति अत्र सीयुटि परे अत्र चिणवद् भावात् चिणवदिट् भवति चिणवद् भावात् अत्र गुणाद् वृद्धौ सति कार्यशिष्ट हारिशिष्ट भवति आर्धातुके प्रति क्रियेते ह्रियेते अत्र न भवति एतद् विषयगते एतदपि उदाहरणं न भवितुमर्हति यका व्यवहितत्वात् न भविष्यति यतो हि यकः व्यवधानं वर्तते तो यकः व्यवधानस्य अत्र सत्वात् क्रियेत ह्रियेत अत्र तु न भवितुमर्हति चिण्वदित् भावः यतो हि यकारः यः वर्तते सः वलादित्वं तत्र नास्ति तर्हि कथम् अत्र भवितुमर्हति तदा उच्यते एवं इदं तर्हि उदाहरणं स्तुवीत स्तुवीत इत्यत्र तु स्यादेव तदा उच्यते क्रियेत ह्रियेत इत्यपि उदाहरणं भवितुमर्हति ननु चोक् तत्र इदं चापि उदाहरणं क्रियेते ह्रियेते उच्यते ननु चोक्तं यका व्यवहितत्वात् न भविष्यति तर्हि किं करणीयं यक एव तर्हि मा भूत् यकः एव विधानं न स्यात् तर्हि किञ्च स्यात् तत्र पूर्वं वृद्धिः वृद्धौ कृता अत्र युक् स्यात्
युगागमः स्यात् तेनापि क्रियेते ह्रियते इत्यस्य सिद्धिः स्यात् यकः आवश्यकता एव नास्ति इति एवं रूपेण एतस्य विषये अत्र विचारः भगवता भाष्यकारेण कृतः। अत्र विषये किंचित् विचारणीयम्। एतस्य आर्धातुके इति अधिकार सूत्रस्य अतो लोपः इति सूत्रेण अतो लोपः इति उदाहरणम् अत्र दत्तम्। अनन्तरं यस्य हल् इति यलोपस्य उदाहरणं दत्तम्, णिलोपस्य उदाहरणं दत्तम्, आतो लोपिष्यति आकारलोपस्य उदाहरणं दत्तम्, ईत्वम् इत्यस्यापि उदाहरणं घूमास्था गापा जहाति सल हल इति सूत्रेण। एवं ग्लेयात् मिलेयात् स्नायात् इत्यादि उदाहरणानि अत्र एत्वस्य दत्तानि। एवं अत्र कार्यशिष्ट हारिशिष्ट इति उदाहरणानि स्यूटि परे चिण् भावस्य दत्तानि। तत्र भाष्यकारः एतेषाम् उदाहरणानां समेषां समीक्षणं कृतवान्। स च समीक्षा समये अत्र प्रथमं यदुदाहरणम् अतो लोपः इत्यस्य तद् विषये तत्र भूयांसं विचारं कृतवान्, किन्तु तत् प्रयोजनं भवितुमर्हति कथमिति कथंचित् इति विषये सः तत्र विचारं कृतवान्। एवमेव अत्र यलोप विषयेपि विचारं कृतवान्, स्वीकृतवान् अपि। तथैव आतलोप विषये यस्याला इति आतलोप चेत् सूत्रेण तो यादृशं प्रयोजनं तत् स्वीकृतवान्। एवं ईत्व विषये प्रयोजनं स्वीकृतवान्, एत्व विषये प्रयोजनं स्वीकृतवान्, किन्तु चिणिवद्भाव विषये यत् प्रयोजनम् अत्र दत्तम् आसीत् तस्य तु खण्डनं कृतवान्। अत्र प्रश्नः भवति तत् प्रयोजनं खण्ड्यते वा न वा खण्ड्यते इति तावत् विचारणीय विषयः। अत्र विषये यद् भाष्यकारः वृद्धिः यक एव तर्हि मा भूत् किंच स्यात् वृद्धिः वृद्धौ कृतायां युक् प्रसज्येत इत्युक्तवान्। अनेन तत् चिण्विर्दिशविषये युट् चिण्विर्भाव विषये तत्र खण्डनं कृतवान्। तद्विषये कैयटः अत्र सम्यक् विचारयति। कथयति एतच्च ण्यल्लोपा वियङ् इत्यदनपेक्ष उक्तम्। अत्र हि चिण्वद्भावात् अतो लोपः अपि प्राप्तः वृद्धिश्च यावादिभ्यो हि शपः लुक् विधानेन सार्वधातुके परे अतो लोपः भावः ज्ञापितः इति स्वाश्रयः अतो लोपः मा भूत् चिण्वद्भावात् चिणि तथा तथा तस्य दर्शनात् स्यादेव। भाष्यकारेण तु प्राप्तिमात्रं वृद्धेः आश्रित्युक्तम् इति समाधानं स प्रस्तौति। अर्थात् भाष्यकारः तमपि स्वीकरोति, केवलं वृद्धिम् आश्रित्य तथा उक्तवान् भाष्यकारः। अथवा दोषोपलक्षणं वृद्धि अतो लोपेपि रूपा सिद्धि प्रसंज्ञात् वृद्धौ कृतायाम् आद्गुणः च प्राप्नोति युक् च तत् वर्णादंगम बलीयः इति युक् प्रसंगः इट् प्रसंग तु विशेषाभावान् न कथितः। तेन अत्र वृद्धि अत्र स्वीकृतापि वर्तते। तो एवं रीत्या तर्हि चिण्वदिट् विधान विषयः यः प्रयोजन विशेषः स खण्डितः भवति इति अनेन ज्ञाप्यते। अस्तु तावत् अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।